वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां रसाभ्यां भूषणां मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिब्रह्मादिसेवितां पार्श्वे पङ्कजशङ्खपद्मनिधियुक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते सबलतरां सुगन्धमाल्यशोभे भगवते वल्लभे मनोज्ञे त्रिभुवनभूतिकैर्प्रसीदमह्यं ऋग्वतिं विद्यां सर्वभूतैकप्रदां श्रद्धाविभूतिं सुरभिं नमां परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां सदां सुरां धन्यामि रत्नैः लक्ष्मीं नित्यपुष्टां विभावरीम् आदित्यं चरितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां वृद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं